अश्विन मासे शुभे शुक्लपक्षे शुक्लपणपणतिथोयां नाम विशां संवत्सरे दक्षिणायने शरदऋतौ अश्विनी मासे शुक्लपक्षे तृतीया शुभतिथौ बुधवासरे वतानां चित्राशुभानाम् ऐन्द्रे शुभयोगे तैदुल शुभकरणे तुला राशि स्थिते चन्द्रे कन्या राशि स्थिते सूर्ये मिथुन राशि स्थिते देवगुरु बृहस्पति सकलमनवाञ्छित कामना संसिद्ध्यर्थे धर्म अर्थ काम मोक्षगति चतुर्विध पुरुषार्थाय तन्नान्तर्गते अमुक अमुक नामने यजमान्याः श्रीमान् निकेश पाण्डेजी नामकस्य यजमानस्याः अमुक गोत्र शाण्डिल्य गोत्रोत्पन्नस्याहं शपत्निकोऽहं पूजादेव्याः नामनेः शाण्डिल्य गोत्रोत्पन्नस्याहं तत्र पुत्राय ईशान केशव नामक ऋषभ नामकस्य बालकाः शाण्डिल्य सा कुटुम्ब परिवारस्याः श्रीमान् हेमंत जी नामकस्य यजमानस्याः अमुक गोत्रोत्पन्नस्याहं भारद्वाज गोत्रोत्पन्नस्याहं शिवानी देव्याः नामनेः भारद्वाज गोत्रोत्पन्नस्याहं तस्य पुत्र पुत्री नामनेः आन्या नामकस्य कन्या आयांश नामकस्य बालकाः भारद्वाज गोत्रोत्पन्नस्याहं श्रीमान मुकेश कुमार जी नामकस्य यजमानस्य अमुक गोत्राय कौशिक कौशिक गोत्रोत्पन्नस्याहं सोनी देव्याः नामने कौशिक गोत्रोत्पन्नस्यं पुत्राय पुत्रवधू पौत्राय पौत्री सभी का नाम ले लें। शाह कुटुंब परिवारस्याः श्रीमान अजय खरे जी नामकस्य यजमानस्याः तत्र नीता देव्याः नामने कश्यप गोत्रोत्पन्नस्याहं तत्र पुत्राय पौत्राय पौत्रवधू अनित खरे जी नामकस्य यजमानस्याः पुत्रवधू निधि देव्याः नामने अभ्यान नामकस्याः अनाया नामकस्याः सा कुटुंब परिवारस्याः सूक्ष्म श्रीमान जोगिंदर जी नामकस्य यजमानस्याः अनुपस्थित उपस्थित सपत्निकोऽहं तन्नान्तर्गते यदुवंशी गोत्रोत्पन्नस्याहं तस्तनिस्नामकस्य बालकाः सकुटुम्ब परिवारस्याः तत्श्रीमान् पवन दुबे जी नामकस्य यजमानस्याः गोत्र गौतम गोत्रोत्पन्नस्याहं सपत्निकोऽहं भावना देव्याः नामने गौतम गोत्रोत्पन्नस्यां तस्य पुत्राय तनय नामकस्य बालका अनय नामकस्य बालकाः अमुक नामस्य सा कुटुम्ब परिवारस्याः तत्श्रीमान् शैलेश कुमार जी नामकस्य यजमानस्याः यदवंशी गोत्रोत्पन्नस्याहं सपत्निकोऽहं सोनी कुमारी सोनी सोनी देव्याः नामने यदवंशी गोत्रोत्पन्नस्यां तस्य पुत्राय प्रियांशु दीपांशु प्रियांशु दीपांशु नामकस्य बालकाः सकुटुम्ब परिवारस्याः तत्श्रीमान् आनंद जी ना उपाध्याय जी नामकस्य यजमानस्याः अमुक गोत्राय सपत्निकोऽहम् अमुक गोत्राय उपाध्याय गोत्रोत्पन्नस्यां सपत्निकोऽहम् निधि देव्याः नामने तस्य बालिकाः देवांश नामकस्य बालका शिवांगी नामकस्य कन्याः उपाध्याय गोत्रोत्पन्नस्याहम्। यहाँ पे अपना नाम ले लीजिए माता जी, बालकों का नाम सभी का। आपने सुशीला देव्या नाम ने अमुक गोत्राय अंग्रेज गोत्रोत्पन्नस्याम, बालकों का सभी का आप भी ले लीजिए नाम सभी का। सकुटुंब परिवारस्याः मंदिर जनाय उपस्थिताय, जो शिवालय में भी हैं सभी लोग अपना अपना नाम ले लें। मंदिर के आगे पीछे जो भी हैं, सोसाइटी में जहां तक मेरी आवाज जा रही हो, सभी लोग अपना अपना नाम, अपना अपना गोत्र, अपने बालकों का गोत्र माँ भगवती के श्री चरणों में अपनी प्रार्थना को निवेदित करते हुए सकल मनवांछित कामना संसिद्धर्थे धर्म अर्थ काम मोक्षगति चतुर्विध पुरुषार्थाय अमुक नामने श्रीमान अंशुमन जी नामकस्य यजमानस्य अमुक गोत्राय गर्ग गोत्रोत्पन्नस्यां शाकुटुम्ब परिवारस्याः सुख समृद्धि प्राप्त्यर्थे निमित्तेन माँ भगवती। चंद्रघंटा देव्याः चरणयोर्भक्ति प्राप्ति कामनाः प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणीं तृतीयं चंद्रघंटे कूष्माण्डे चतुर्थकं पंचम चंद्रमा षष्ठं कात्यायनी च सप्तमं कालरात्रि च महागौरी च अष्टमं नवमं सिद्धदात्री च नवदुर्गां प्रकीर्तिता नवदुर्गा देव्याः कृपा प्राप्त्यर्थे पूर्ण आशीर्वाद फल प्राप्ति कामनाः निमित्तेनाः श्री गणपत्यादि देवतानां पंचोंकार देवी देवता कलशवरुण देवताः अमुक नामने सुसिद्धिं आयु आरोग्यता प्राप्त्यर्थे निमित्तेन मान सम्मान यश कीर्ति राजक्षेत्रे प्राप्त्यर्थे रोग दोष भय पीड़ा निर्गतिकां डाकनी शाकनी पिशाचनी यक्ष गंधर्व भूत प्रेत बाधा निमित्तिकां निमित्तेन संकल्पं कर्मणा कार्यस्य वयं करिष्यामहे। जल्दी जल्दी जाना। सकल मनवांछित कामना संसिद्ध्यर्थे हाथ में जल दीजिए। जल ले हाथ में धोना नहीं है, जल हाथ में लेकर के अपनी कामना को रखना भगवती के चरणों में। जो जिसकी कामना हो, कहा गया जा की रही भावना जैसी प्रभु मूरत देखई तिन तैसी। अपनी भावना को भगवती के श्री चरणों में निवेदित करिए। अगर माता को लगेगा तो वाकई में आपका स्वीकार करेंगी। हम आप सब एक दूसरे को कर सकते हैं, भगवान को नहीं टहला सकते। तो भगवान के श्री चरणों में अपनी कामना को हम लोग रखते हैं। माँ भगवती आपकी समस्त कामनाओं को सिद्ध करें, ऐसी कामना भगवती के श्री चरणों में हम करते हैं। हरि ओम जागृतौ धूरमुदैति दैवन्तैदवैति दूरङ्गमं ज्योतिकां ज्योतिरे तं तन्मे मनः शिव संकल्पः मस्तु। और माता रानी के चरणों में छोड़ दीजिए। शिव संकल्प मस्तु। चलिए क्रम से फिर पुनः अक्षत पुष्प दीजिए हाथ में। क्रम से सभी देवताओं का हम पूजन करेंगे। यार दो प्लेट में कर लीजिए ना, अक्षत पुष्प जो कुछ उधर दीजिए, कुछ उधर दीजिए। वही तो पीछे पास कीजिए सब लोगों को। अरे अंकित खरे जी झाले काम कर रहे हैं ये आप पता ही आपको सब दे दो भाई सब दे दो। त्वा गणपति गुंगवामहे प्रियाणां त्वा प्रियपति गुंगवामहे निधीनां त्वा निधिपति गुंगवामहे पशो मम आहं जानि गर्भमातुमजासि गर्भधम्मा। ओम गं गणपतये नमः। ओम अम्बे अम्बिके अम्बालिके नमानितिकस्नासुद्रिकाशुद्रिकां कम्पीलवासिनीं। ओम अम्बिकाय नमः। ओम नमः संभवाय च मय भवाय च नमः शंकराय च महेश्वराय नमः शिवाय शिवतराय श्री भगवती शाम्ब सदा शिवाय नमः। ओंकारबिंदु संयुक्तं नित्यं ध्यायन्ति योगिना कामदं मोक्षितं चैव। ओम नारायण नमो नमः। छोड़िए। ओम श्री सदय लक्ष्मी सपत्न्यापहोरात्रे पार्श्वे नक्षत्राणि रूपमश्नो व्याप्तं महिषन्नघाणां ओम वैगाणा सर्वलोकं महिकाणां श्रियाय नमः। ओम हरि ओम खड्गं चक्रगदे सुचापरिगां शूलं भुशुण्डिं शिराशङ्खं सन्दधति करैतदैनां सर्वाङ्गभूषाभृतां नीलास्माकुटिमाशपाददशिकां सेवे महाकालिकां यामास्तोदपिते हरौ कमलजं हन्तुं मधुं कैडवं। ओम श्री दुर्गार्पणमस्तु। ओम हरि ओम मा क्षेम क्षेत्रपालाय नमः, बटुक भैरवाय नमः। ओम नमो सर्वेभ्यो जय च पृथिवी मनोजय अंतरिक्षे जय पितेभ्यः सर्वेभ्यो नमः। नागराजाय नमः, वास्तुपुरुषाय नमः। ओम सौर्य सौर्यमथेन्दरोच्च पदवीं सदमङ्गलं मङ्गलासद बुद्धिं च बुधो गुरोच्च वृतां शुक्रं सुखं संसनिं राहुर्बाहुबलं करोति सततं केतुं कुलोसन्नतिं नित्यं प्रीतिकरा भवन्तु मम ते सर्वे नकूला गृहा नवग्रहादि देवताभ्यो नमः। हरि ओम मा गौरी परमा सची मेघा सावित्री विजया जया देवसेना शुभा स्वाहा मातरौ लोकमातरारिष्टि पुष्टि तदा तुष्टि आत्मनः कुलदेवता गणेशेनाधिकारे तो वृद्धो पूजस्य षोडशा। ओम षोडशमातृकेभ्यो नमः। ओम जयन्ती मंगला काली भद्रकाली कपालिनीं दुर्गां क्षमा शिवा धात्री स्वा स्वधा नमोस्तुते। जय त्वां देवी चामुण्डे जय भूतातिहारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते। शरणागत दीनाथा परित्राण परायणीं सर्वस्यात हे देवी नारायणी नमोस्तुते। गंगे शवनश्चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी जले अस्मिन् सन्निधं कुरु अमां पते। वरुण देवताभ्यो नमः। वरुण देव कलश देवताभ्यो नमः। सर्वे आवाहि देवी देवताभ्यो नमः। पूजयामि स्थापयामि पूजयामि।